Hare Krishna, we are learning Panduranga Ashtakam in view of Ashadha Ekadashi to follow soon. And we have completed 5 verses. Today we will learn from the 6th verse. All of you repeat after me. Kirita Kirita Ujjwalat Ujjwala Sarva Sarva Dik Dik Pranta Pranta Bhagam Bhagam Suraihi Suraihi Architam Architam Divya Divya Ratnaihi Ratnaihi Anarghaihi Anarghaihi Tribhangakritim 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 Barha Malya Malya Avatamsam Avatamsam Barha Malyavatamsam Brahma Malya. ये दो बार आया गया क्या मालूम नहीं। एनीवे, परब्रह्मलिंगम परब्रह्मलिंगम भजे भजे पांडुरंगम। पांडुरंगम। Translation: I worship Lord Panduranga, the transcendental manifestation of the Supreme Brahman, whose radiant crown illumines the farthest reaches of all directions, who is worshipped by the celestial beings with priceless divine jewels, who stands in the graceful threefold bending posture, and who is adorned with a peacock feather and a beautiful garland. Line by line, prose mode में सीखेंगे। किरीटोज्ज्वल सर्वदिक् प्रांत भागम किरीटोज्ज्वल सर्वदिक् प्रांत भागम किरीटोज्ज्वल सर्वदिक् प्रांत भागम किरीटोज्ज्वल सर्वदिक् प्रांत भागम सुरैरर्चितं दिव्यरत्नैर् अनर्घैः सुरैरर्चितं दिव्यरत्नैर् अनर्घैः त्रिभंगाकृतिं बर्ह माल्यावतंसं त्रिभंगाकृतिं बर्ह माल्यावतंसं परब्रह्मलिंगं भजे पांडुरंगम। परब्रह्मलिंगं भजे पांडुरंगम। दो दो लाइन। किरीटोज्ज्वलत् सर्वदिक् प्रांत भागम सुरैरर्चितं दिव्यरत्नैर् अनर्घैः किरीटोज्ज्वल सर्वदिक् One more time, ये श्लोक थोड़ा टफ है। किरीटोज्ज्वलत् सर्वदिक् प्रांत भागम सुरैरर्चितं दिव्यरत्नैर् अनर्घैः किरीटोज्ज्वल सर्वदिक् प्रांत भागम त्रिभंगाकृतिं बर्ह माल्यावतंसं परब्रह्मलिंगं भजे पांडुरंगम। त्रिभंगाकृतिं। माल्यावतं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। त्रिभङ्गाकृतिं बर्हमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। त्रिभङ्गाकृतिं ब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। पूरा श्लोक। किरीटोज्ज्वलत् सर्वदिक् प्रान्त भागं सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गाकृतिं बर्हमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। सर्वदिक्प्रान्तभागं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। किरीटोज्ज्वलत् सर्वदिक् प्रान्त भागं सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गाकृतिं बर्हमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। किरीटोज्ज्वलत् सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गामालावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। ट्यून में सीखेंगे। फर्स्ट टू लाइंस एक साथ में बोलूंगा। किरीटोज्ज्वलात् सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घैः किरीटोज्ज्वलत् सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घैः किरीटोज्ज्वलत् सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गाकृतिं बर्हमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। त्रिभङ्गाकृतिं बर्हमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। पूरा श्लोक। किरीटोज्ज्वलत् सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गाकृतिं बर्ह माल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। और एक बार। किरीटोज्ज्वलत् सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गाकृतिं बर्हमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। पूरा श्लोक दो बार हो गया ना? Yes, Prabhuji. अभी 7th श्लोक लेंगे। Let us see the individual words first. विभुम विभुं वेणुनादम वेणुनादं चरन्तं चरन्तं दुरन्तं दुरन्तं स्वयं स्वयं लीलया लीलया गोपवेशं गोपवेशं दधानं दधानं गवां गवां वृन्दक वृन्दक आनन्ददं आनन्दं आनन्ददं आनन्दनं चारुहासं चारुहासं परब्रह्मलिङ्गं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। भजे पाण्डुरङ्गम्। Line by line. विभुं वेणुनादं चरन्तं दुरन्तं भूवेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवासं दधानं स्वयं लीलया दधानं गोपवेशं। ओके, स्वयं लीलया गोपवेशं दधानं स्वयं लीलया गोपवेशं दधानं गवां वृन्दकानन्ददं चारुहासं गवां वृन्दकानन्दं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं गवां वृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। गवां वृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। पूरा श्लोक। विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं गवां वृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं गवां वृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। Now all of you repeat after me in the tune. विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं विभुं वेणुनादं चरन्तं दुरन्तं लीलया गोपवेशं दधानं विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं गवां वृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। गवां वृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। गवां आरुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। पूरा श्लोक। विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं ददानम्। गवां वृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। विभुं वेणुनादं दुरन्तं स्वयं लीलया ददानं विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं ददानम्। गवां वृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया ददानं भजे पाण्डुरङ्गम्। श्लोका नंबर 8। दो बार हो गया ना पूरा श्लोक? Yes Prabhuji. Yes Prabhuji. Synonyms. अजम, अजम, रुक्मिणी प्राण संजीवनम, रुक्मिणी प्राण संजीवनम, तम, तम, परम धाम, परम धाम, कैवल्यम, कैवल्यम, एकम, एकम, तुरीयम, तुरीयम, प्रसन्नम, प्रसन्नम, प्रपन्न, प्रपन्न, आर्तिहम, आर्तिहम, प्रपन्नार्तिहम। अदे प्रपन्नार्तिहम। दो बार दिया है यही। देवदेवम, देवदेवम, परब्रह्मलिंगम, परब्रह्मलिंगम, भजे पांडुरंगम, भजे पांडुरंगम। अजम रुक्मिणी प्राण संजीवनम तम, अजम रुक्मिणी प्राण संजीवनम तम, परम धाम कैवल्यम एकम तुरीयम, परम ब्रह्म कैवल्यम एकम तुरीयम, प्रसन्नं प्रपन्नार्तिहं देवदेवं, प्रसन्नं प्रपन्नार्तिहं देवदेवं, परब्रह्मलिंगं भजे पाण्डुरङ्गं, परब्रह्मलिंगं भजे पाण्डुरङ्गं। दो दो लाइन। अजम रुक्मिणी प्राण संजीवनम तम परम धाम कैवल्यम एकम तुरीयम, अजम रुक्मिणी प्राण संजीवनम तम परम धाम कैवल्यम तुरीयम, प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिंगं भजे पाण्डुरङ्गं, प्रपन्नार्तिहं देवदेवं ब्रह्मलिंगं भजे पाण्डुरङ्गं। पूरा श्लोक। अजम रुक्मिणी प्राण संजीवनम तम परम धाम कैवल्यम एकम तुरीयम, प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिंगं भजे पाण्डुरङ्गं, अजम रुक्मिणी प्राण संजीवनम तम परम धाम कैवल्यम एकम तुरीयम, देवदेवं पाण्डुरङ्गं। Let us learn in the tune two lines together. अजं रुक्मिणी प्राण संजीवनं तं परं धाम कैवल्यमेकं तुरीयम्। अजं रुक्मिणी प्राणसञ्जीवनं तं परं धाम कैवल्यमेकं तुरीयम्। अजं रुक्मिणी प्राण संजीवनं तं परं धाम कैवल्यमेकं तुरीयम्। अजं रुक्मिणी प्राणसञ्जीवनं तं धाम कैवल्यमेकं तुरीयम्। प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। भजे पाण्डुरङ्गम्। प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। पूरा श्लोक। अजं रुक्मिणी प्राण संजीवनं तं परं धाम कैवल्यम् एकं तुरीयम्। प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। अजं रुक्मिणी प्राणसञ्जीवनं तं धाम कैवल्यमेकं तुरीयं। प्रसन्नं प्रपन्नार्तिहं देवदेवं पाण्डुरङ्गम्। अजं रुक्मिणी प्राण संजीवनं तं परं धाम कैवल्यमेकं तुरीयम्। प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। अजं रुक्मिणी प्राणसञ्जीवनं परं धाम कैवल्यमेकं तुरीयम्। शरणं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। भजे पाण्डुरङ्गम्। Shloka number 9, last. It is in the form of Phalashruti, which we will learn now. Stavam Pandurangasya Vai Punyadam Ye Pathanti Ekachittena Bhaktya Cha Nityam Bhavambonidhim Te api Tirtva Antakale Harer Alayam Shashvatam Prapnuvanti. Let us see the translation. Those who daily recite this sacred hymn in praise of Lord Panduranga with one-pointed attention and sincere devotion certainly attain great spiritual merit. Having crossed the vast ocean of material existence, they ultimately reach the eternal abode of Lord Hari at the end of their lives. अभी प्रोस मोड में सीखेंगे। स्तवं पाण्डुरंगस्य वै पुण्यदं ये पठन्त्येकचित्तेन भक्त्या च नित्यम्। पठन्त्येकचित्तेन भक्त्या च नित्यम्। भवाम्भोनिधिं तेऽपि तीर्त्वन्तकाले। भवाम्भोनिधिं तीर्थान्तकाले। हरेर् आलयं शाश्वतं प्राप्नुवन्ति। हरेर् आलयं शाश्वतं प्राप्नुवन्ति। दो लाइन। स्तवं पाण्डुरङ्गस्य वै पुण्यदं ये पठन्त्येकचित्तेन भक्त्या च नित्यम्। स्तवं पाण्डुरङ्गस्य वै पुण्यदं ये पठन्त्येकचित्तेन भक्त्या च नित्यम्। भवाम्भोनिधिं तेऽपि तीर्थ्वन्तकाले हरेरालयं शाश्वतं प्राप्नुवन्ति। भवाम्भोनिधिं तेऽपि तीर्थान्तकाले हरेरालयं शाश्वतं प्राप्नुवन्ति। अभी दो लाइन जून में सीखेंगे। स्तवं पाण्डुरङ्गस्य वै पुण्यदं ये पठन्त्येकचित्तेन भक्त्या च नित्यम्। स्तवं पाण्डुरङ्गस्य वै पठन्त्येकचित्तेन भक्त्या च नित्यम्। स्तवं पाण्डुरङ्गस्य वै पुण्यदं ये पठन्त्येकचित्तेन भक्त्या च नित्यम्। स्तवं पाण्डुरङ्गस्य वै पुण्यदं पठन्त्येकचित्तेन भक्त्या च नित्यम्। भवाम्भोनिधिं तेऽपि तीर्थ्वान्तकाले हरेरालयं शाश्वतं प्राप्नुवन्ति। भवाम्भोनिधिं तेऽपि तीर्थ्वान्तकाले प्राप्नुवन्ति। भवाम्भोनिधिं तेऽपि तीर्थ्वन्तकाले हरेरालयं शाश्वतं प्राप्नुवन्ति। भवाम्भोनिधिं तेऽपि तीर्थान्तकाले हरेरालयं शाश्वतं प्राप्नुवन्ति। पूरा श्लोक। स्तवं पाण्डुरङ्गस्य वै पुण्यदं ये पठन्त्येकचित्तेन भक्त्या च नित्यम्। भवाम्भोनिधिं तेऽपि तीर्थ्वन्तकाले हरेरालयं शाश्वतं प्राप्नुवन्ति। स्तवं पाण्डुरङ्गस्य वै पुण्यदं पठन्त्येकचित्तेन भक्त्या च नित्यम्। भवाम्भोनिधिं तेऽपि तीर्थान्तकाले शाश्वतं प्राप्नुवन्ति। एंड में जो श्लोक है इसमें आया क्या भी हो, एनीवे इसके नीचे कुछ नहीं प्रभु। अच्छा, वो उन्होंने पेस्ट नहीं किया, एनीवे नो प्रॉब्लम। अभी हम आज सीखा हुआ श्लोक एक बार रिवाइज करेंगे। 6, 7, 8, 9 आपको सिर्फ सुनना है। किरीटोज्ज्वलत् सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गाकृतिं बर्हमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। और एक आगे गया ऐसा लगता है, ये यही है I think. यही है प्रभु जी, 7 है, बराबर है प्रभु जी, सही है। 4 फिर 6 रह गया। 6 हो गया प्रभु जी, अभी 6 हो गया प्रभु जी, अभी 6 आपने बोला। हाँ भी 7th। विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानम् गवां वृन्दकानन्ददं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। Shloka number 8. अजं रुक्मिणी प्राणसञ्जीवनं तं परं धाम कैवल्यमेकं तुरीयम् प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। 9th verse. स्तवं पाण्डुरङ्गस्य वैपुण्यदं ये पठन्त्येकचित्तेन भक्त्या च नित्यं भवाम्बोनिधिं तेऽपि तीर्थ्वन्तकाले हरेरालयं शाश्वतं प्राप्नुवन्ति। हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम हरे राम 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 हरे हरे राम राम हरे।